शीतपेन संसिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु अस्मिन् संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः अन्येन्द्राणि देशेतानि भूतानां च सुरेशया भूतेषु सत्त्वं तत्त्वे व्याप्यते विभुर्मम धीरूपेणातिकानि व्याप्य स्थिता जगत् नमस्तस्यै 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 नमः अद्भुतासुरेषु संशयः तथा सुरीलेषु संयुक्ता ऋतुसानसुरेश्वरी भुवानि रुद्राणि ऋतुचापदां चातुर्स्वादिरतेवसुरनमस्ते या चास्मिता तत्सते हन्ति न च हन्ति न च सर्वतरुत